अम्भस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंषि समनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्धः यस्मिन्निदगुं च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तद्भव्यमा इदं तदक्षरे परमे व्योमने येनावृतं खं च दिवं महीं च येनादित्यस्तपति तेजसा व्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजा यतः प्रसूदा जगतः प्रसूदी तोयेन जीवान् व्यजसर्ज भूम्यां यदोषधीभ्यः पुरुषान् पशुश्च विवेश भूतानि चराचराणि।